వెల్కమ్ టు దైవాస్ దైవీగం नमस्ते शरण्ये शिवेशानुकम्पे नमस्ते जगद्व्यापिके विश्वरूपे नमस्ते जगद्वन्द्यपादारविन्दे नमस्ते जगत्तारिणीत्राहिदुर्गे नमस्ते जगच्चिन्त्यमानस्वरूपे नमस्ते महायोगिनीज्ञानरूपे नमस्ते नमस्ते सदानन्दरूपे नमस्ते जगत्तारिणीत्राहिदुर्गे हनाथस्य दीनस्य तृष्णातुरस्य भयार्तस्य भीतस्य बद्धस्य जन्तोः त्वमेका गतिर्देवि नमस्ते जगत् अरण्ये रने दारुणे शत्रुमध्ये नले सागरे प्रान्तरे राजगेहे त्वमेका गतिर्देवि निस्तारनौका नमस्ते दुर्गे, अपारे महादुस्तरे द्यन्तघोरे विपत्सागरे मज्जतां देहभाजाम् तो अमेरिका घटिर देवी रहेतुर् नमस्ते जगत्तारिणीत्रागि दुर्गे नमश्चण्डिगे चण्ड दुर्दण्ड लीला समुत्कण्डिता शेषशत्रोः त्वमेका गतिर्देवि निस्तार बीजं नमस्ते जगत्तारिणीत्रागि दुर्गे त्वमेका सदा राधिता सत... वादिनी अनेका किला क्रोधनात्क्रोतनिष्ठा इडापिङ्गला त्वं सुषुम्ना च नाडी नमस्ते दुर्गे नमो देवि दुर्गे शिवे भीमनादे सदा सर्वसिद्धि धातृस्वरूपे विभुतिश्शचीकालरात्रि सती त्वं नमस्ते जगत्तारिणीत्राहि दुर्गे शरणमसिसुराणां सिद्धविद्याधराणां मुनिमनुजपशूनां दस्युभिषात्रासितानां नृपतिगृहगतानां व्याधिभिःपीडितानाम् त्वमसि शरणमेका देवी दुर्गे प्रसीद इदं स्तोत्रं मया प्रोक्तम् आपदुद्धारहेतुकं त्रिसन्ध्यमेकसन्ध्यं वा पठनाद् घोरसङ्कटात् मुच्यते नात्र सन्देहो भुवि स्वर्गे रसातले सर्वं वा श्लोकमेकं वा यः पठेद्भक्तिमांसदा स सर्वं दुष्कृतं त्यक्त्वा प्राप्नोति परमं पदं पटनादस्य देवेशी किं न सिध्यति भूतले सवराजमितं देवी सङ्क्षेपात्कथितं मया इति श्रीसिद्धेश्वरितन्त्रे उमामहेश्वरसंवादे श्रीदुर्गा आपदुत्थारस्तोत्रम्